जाते खेदाय परिश्रमं दूरीकुर्यात् किंच गोकुलवासिनां सर्व सौभाग्य दानार्थम् आगतः स कथं विश्वसा कबरा केशपाशा सजो यस्य तादृशी पश्येत् अनेन सर्वाभरणानाम् एव तिरोभाव सूचितः एवम् एतादृश परिश्रमं दृष्ट्वा इतस्ततः पर्यटनं खेदं मुख शोषो महति च ग्लानि इत्यादि परिशब्दार्थः तत्रापि भगवत् कृष्ण सदानंद अननुभूत दुख दुखितानां च समक्षं पर दुःखमपि न पश्यति एतत्पूर्वं यशोदा दुःखं दृष्ट्वा कुपयाप्तः मातार्थं खिन्न गात्रार्थं खिन्न भावार्थं च स्वस्यैव स्वयं बन्धकरूपगुणाम् अंगुल्यतय भूतो जातः दाभ्यां पूरितम् अंगुलमात्रं च बन्धनं जातं तदा तस्यैव स्वयमेव बन्धनेन जाते आसीत् प्रकरणाग्रहीत इति अव्यक्तत्वात् च उक्तम् ननु किमर्थं भगवान् एव बन्धनरूपो जाति इति चेत् एवमिति एवं अपकारिणे लोके स्वकीयत्वमात्रमपि मानेनपि एतावती अभूत पूर्व करोति इति स्वकृतं भक्तवश्यता प्रदर्शनस्यापि प्रयोजनं हरिनेति सहि सर्वदुःखहर्ता तत्सिद्ध्यर्थं सम्बन्धेन दुःखहर्तृत्वे अपि प्रसंगा संसार विलयस्यादिति सम्बन्धार्थं कृपालुत्वां प्रदर्शयति कृपा च सर्वधर्माभ्यो बलिष्ठेति वक्तुं भक्तवश्यता शब्देन उक्त्वा ननु भक्ता चेत् धर्मधर्मिणाम् उपमर्दः क्रियते तदा स्वरूपस्य प्रच्युतेत पूर्णं भावात् प्रदर्शनमपि व्यर्थं स्यादिति आशंक्या सवशेनापि सहि स्ववश एव न केनापि उपमर्द अनेन फलसाधकत्वमुक्तं फलरूपत्वमः कष्टेनेति ननु एवं कृते अन्यो महान् ब्रह्मादि नमस्यते ततो महात्मनस्य च न्यून्यभावात् न तथापि अलब्धमिति आशंक्य अस्य इदं शेश्वरवश इति तथा अधिष्ठातु देवता सहितं सर्वं जगत् यस् वसे ततो न अन्यथा भावे न केचिदपि कर्तुं शक्यत इति भावः ननु एतादृशो भावपूर्वमपि सिद्ध तथा शास्त्रप्रसिद्धत्वात् किं प्रदर्शनी इति आशंक्याः न मां विरञ्च इति इमं प्रसादं न कश्चित् प्राप्तवान् भक्ता एव हि महान्तः प्राप्नुवन्ति तथा भक्तेषु भक्ता च स्वरूपतस्य महान्तः तथा पुत्रो ब्रह्मात्मस्तु प्रवृत्ति मार्ग सर्वधर्म प्रवर्तक सर्वेषां हेतुभूत तथा महादेव अपि पौत्र सर्वनिवृत्ति धर्म प्रवर्तक प्रलयकर्ता गुणावतारस्य सर्वपरित्यागेन तपसि ततोपि लक्ष्मी भार्या च ब्रह्मानन्दभूता पुरस्य अपि लब्धपदा च जगज्जनना निरन्तरं पादसेवनं परा एव एते त्रय यदि इमं प्रसादं न प्राप्तवन्तः तदा को अन्य प्राप्तमर्हति तदा इमं प्रसादं न वा विरञ्च न वा भव न वा श्रिय प्रत्येक समुदायाभ्यां प्रसादं न लेभिरे न च तेषां दोषो अस्ति इति संक्रियम् अतः तयोरपि अङ्गमेव सम्यक् आश्रयन्ति एका वक्ष अन्यन्य अभिमन्य पादाविति तेषां त्रयाणमपि गुणावताराणां यद्दुर्लभं तदन्येषां दुर्लभमेव सक इति आशंक्य प्रसादम् अनुवदति गोपीय तत्प्राप्यते जात्या स्वरूपतो अपि हीना प्रसाद स्वत्रैव सिद्ध नहि केनचित् निरूपित सहि सर्वमोचक कचित् आत्मानं बध्नाति खेदस्तु ज्ञानं पति दत्वात् विदेह कैवल्यं वा दत्वात् मोचयितुं शक्यते किंच अनुते महान्त मूढा ये च मूढानुरोधेन अकृतार्थः कथं प्रसाद स्यात् तथा नायं सुखाप इति नहीं अत्र बंधने निरूप्यते किंतु अस्यातासां न कस्यापि सिद्धति यावन्त कर्मणो देहाभिमानिन ये अपि ज्ञानिन निर्भयमानिनो मुक्ता उभयेषां मंथनं च भगवान् सुखापः सुखेन प्राप्तुं शक्य तदेतु देहिनामिति एकत्र देहाभिमानी दोष अन्यत्र निरपेक्ष तदा आत्मपोतमिति आत्मा स्वरूपं पोत संसार समुद्र तरणेन उपायो येषां नहि समुद्र तरणमार्थितो महाराज पार्थति भक्तिमत्तां हि एव सुलभ
तदेतु गोपिकास्तुति अतो गोपिकाया सुतो जात अतः सर्वभवम् आंचितेव भगवता कृतमिति भाव एव अस्मिन् अवतारे भक्तिमतामिति च भक्ते विशेषणम् उक्तम्। ननु एवं भक्तानां स्वमनोरथे सिद्धे गोपिका बहिर्मुख्यो यथा यथं गतः भगवानस्तु तथा न गतः किन्तु तस्यामेव अवस्थायां महत् कार्यं कृतवानित्या कष्टस्य इति। तु शब्दात् पूर्वं सम्बन्ध व्यावर्तयति नायं बन्धनेन व्यग्र अतः कष्ट असाचेत् भगवन्तं वशीकृत्य ततः तिष्ठेत् न किञ्चित् कुर्यात् भगवान् निरोधस्य सिद्धत्वात् सा पुनर्गृहीत्वा कृत्येति अग्रजाता तथा जातायाम् अर्जुनम् अमृक्षाद् आसीत् तत्पातनेन तस्य प्रपंच विस्मरणं करिष्यामीति ननु कोऽयम् अत्याग्रह तथा भातरेति तस्याम् अवस्थायाम् पातने सामर्थ्यम् अस्ति इति ज्ञापयति प्रभुरिति। अर्जुनो जाति विशेष लोको सखी शब्दवाच्यो ननु गोपिकार्थं कथं तयो पातनम् अपराध भावादिति आशंका पूर्व गुह्य काविति देव योनि भूतो वृक्षो जातो अतः तयोर्वृक्षत्वम् अनभिप्रेतं तथापि प्रयोजन भावात् संबंध भावात् किमिति मोचनीया इति आशंक्य धनदा आत्मजाविति धनदा कुबेरो भक्त तस्य पुत्रो ननु तौ महान्तो कथम एवं जातो तथा कुरेति पूर्वं नारद शापेन वृक्ष प्राप्तो ननु नारद किमिति शापं दत्तवान् तदा मदादिति च श्रीमदेन मत्तो अतो मदाद हेतु नारद शापे च वृक्षत्वमिति ननु तथा भावयोगावेव तव किमिति मुख्य नित्याशंक्य हननम् आह नन कुमार मणिग्रेवाविति नन कुबेरो अस्य नलो अति सुंदरः सोऽपि कुब्जतुल्य मणियुक्ता ग्रीवायस्य एवं नाम्ना ख्यातो तेषां नामाख्यानि च न शान्ति तदुद्भाव युक्त किंच श्रिया अन्वितो आद्योऽपि तौ परित्यज्य श्री असि न गता अन्तः कीर्तिर्ष्यो विद्यमानत्वात् उद्धारम् अर्हत इति भागवत श्रीनाम शिवलविचितायां दशम स्कंदे विवरणेन 9वां अध्याय समाप्त। एवं तो 9वां अध्याय भक्तिरुक्तादि दुर्लभा कृष्ण सेवक सख्य से हेतु दशमोच्यते वैराग्यम भगत धर्म षड्गुण अत्यनिर्पते गुणानां भगवत्वाय स एव यतो भवेत् वैराग्यम निवृत्तम तो भगवद वाक्य तो भवेत् विशेषस्तु यद वाक्यम न निवर्तेन किंचित् तादृशं भक्त शापं स्यात् भक्तानाम् एव तादृशम् अतो वैराग्य कथने शापो मोक्षवदिर्मतः शापोद्यम तथा हेतु शापस्यापि प्रसादात् वाक्यस्यापि फलं शीघ्रं श्रुतिश्च अनुग्रह तथा षड्भि द्वादशभि चैव त्रिभि षड्भि तथैव च दशभि पंचभिश्चेति सरलता क्रमतो मतः अपूर्वत्वा श्रोतुमिच्छा तेन प्रश्न परीक्षित तस्यापि तादृशत्वेन तन्मोक्षस्य पुनः पूर्वाध्यायान्ते शापेन यमलार्जुनो जाता इति श्रुत्वा कथं वा तेषां भगवान् उद्धारको जाति इति पृच्छति कथतामिति भगवान् इति संबोधयन् कथनेन सुख दुःख दूरीकरण सामर्थ्यार्थम् एतदिति हृदये बाधकत्वेन स्थितम् तेओ नलकुबोर मणिग्रीवयोर् एकत्र रूपस्य शापस्य कारणं चतुष्टयं तु तेनैव वक्तव्यम् शाप विस्तार विमोक्षणं श्रुतिः भगवत् प्रसादस्येति अतो अधिकद्वयं पृच्छति यद विगहितं कर्मेति यद प्रसिद्धं तादृश शापं हेतुभूतं जातं तद अवश्य विगहितं निंदितं एवेति देवानां तु पापं न संभवति इति प्रश्न किंच येन कृत्वा देवर्षि देवतानामपि मंत्रदृष्टो ततः क्रोधो भवति अनेन शाप हेतु पुष्ट विगहितेन शापो उद्यमः सर्व ही विग्रहित कथं शापं दातुम् उक्तो भवति इति देवर्षिस्तु साधारणं न भवति इति विशेषतो हेतु वक्तव्यः तथा प्रथमं विग्रहितेन शापोद्यमः षड्भिः रुद्रस्येति उन्मादस्य प्रमादस्य निंदिता चरणं तथा महत्वापि तथा दाष्ट्यम् आम सिद्धं महतां दशि दाष्ट्य तयो न संगस्य ततो उद्यमं वीर्यते
प्रथमतो महत्व तथा तद अनुचितम इत्या रुद्रस्य महादेवस्य अरुतरोगान् द्रावयतीति तादृशस्य सेवको रोग संबंधियो अनुचित अनुचर पदेन च पश्चात् देव चलनेन उचितत्वाच्च अनमात्रं विभेदोऽपि दोषयति एतादृशा